प्रियाः छात्राः, गतपाठे वयं लौकिकसंस्कृतसाहित्यस्य आर्षकाव्यस्य, रामायणस्य, महाभारतस्य, पुराणवाङ्मयस्य च विषये पठितवन्तः। संस्कृतवाङ्मयम् अतीव विशालं वर्तते इति भवन्तः सर्वे जानन्ति एव। अत्र संस्कृतसाहित्ये विविधासु विधासु कविभिः साहित्यं, काव्यानि, महाकाव्यानि, खण्डकाव्यानि च विरचितानि विद्यन्ते। अद्य वयं लौकिकसंस्कृतसाहित्यस्य काव्यपक्षस्य दर्शनादीनां च अध्ययनं करिष्यामः। अद्य येषां विषयाणां वयं अस्मिन् चतुर्थे अन्तिमे च भागे अध्ययनं करिष्यामः, ते विषयाः अत्र दीयन्ते मया। महाकाव्यानि, महाकाव्यानां कर्तारः, ऐतिहासिककाव्यानि, खण्डकाव्यानि, गीतिकाव्यानि वा, स्तोत्रसाहित्यं, दृश्यकाव्यप्रकरणं, नाटककाराश्च, चम्पूकाव्यम्, अपि च गद्यकाव्यानि, कथासाहित्यं, साहित्यशास्त्रम्, अलङ्कारशास्त्रं वा, दर्शनानि, अर्वाचीनसंस्कृतसाहित्यं च इति। अत्र सर्वत्र काव्य इति पदम् आगतम्। काव्यम् इति उक्ते सति मनसि प्रश्नः समायाति यत् किं नाम काव्यम्। तत्र पंक्तिरियं तस्य उत्तरं बोधयति। दृश्यश्रव्यत्वभेदेन पुनः काव्यं द्विधा मतम्, अर्थात् दृश्यकाव्यं, श्रव्यकाव्यम् इति काव्यं द्विविधं भवति। अत्र मया इदं रेखाचित्रं रचितमस्ति। काव्यं, काव्यस्य द्वौ भागौ, एकः भागः दृश्यकाव्यम्, अपरश्च श्रव्यकाव्यम्। दृश्यकाव्यस्य अर्थः अभिनेयकाव्यम् इति, अर्थात् रूपकं। तत्र 10 रूपकम् इति प्रसिद्धं पुस्तकम् अस्ति। एतस्मिन् विषये अधिकज्ञानाय तस्य पुस्तकस्य अध्ययनं भवन्तः कर्तुं शक्नुवन्ति। 10 रूपकाणि: नाटकं, सप्रकरणं, भाणः, प्रहसनं, डिमः, व्यायोगः, समवकारश्च, वीथ्यङ्केः, मृगा इति। एवं प्रकारेण 10 विधानि रूपकाणि भवन्ति। रूपकं तत् समारोपात् एवं प्रकारेण अग्रे वर्णनम् आयास्यति। श्रव्यकाव्यस्य अपि भेदत्रयम्: पद्यसाहित्यं, गद्यसाहित्यं, चम्पूश्च। तत्र पद्यसाहित्यस्य अपि भेदद्वयम् अस्ति: महाकाव्यं, खण्डकाव्यं च। गद्यस्य कथाः, आख्यायिकाश्च इति एवं प्रकारेण। यद्यपि केचन कथा, आख्यायिका इति एकमेव इति मन्यन्ते, तो एवं प्रकारेण भवद्भिः काव्यविषये ज्ञातम्। इदानीम् एतस्य काव्यस्य विविधपक्षाणां वयम् अस्मिन् अन्तिमे भागे वर्णनं करिष्यामः। तत्र सर्वप्रथमं महाकाव्यादीनां विषये वयं ज्ञास्यामः। खण्डकाव्यस्य कथायाश्चापि भेदाः भवन्ति। उपर्युक्तेन रेखाचित्रेण इदं स्पष्टं भवति यत् श्रव्यकाव्यस्य गद्यपद्यचम्पूश्चेति भेदत्रयम्। तत्रापि गद्यस्य, खण्डकाव्यस्य च विविधाः प्रकाराः सन्ति। केचन प्रकाराः इदानीं कविभिः नूतनतया सृष्टाः इत्यपि वक्तुं शक्नुमः, यथा गलज्जलिका, विमानकाव्यं, लहरीकाव्यम् एवं प्रकारेण। एतेषामपि अत्र मया पंक्तिशः उल्लेखः क्रियते। खण्डकाव्यस्य प्रकाराः, गद्यकाव्यस्य प्रकाराः। तत्र खण्डकाव्ये सर्वप्रथमम् अत्र भवन्तः पश्यन्तु दूतकाव्यं। दूतकाव्यम् अर्थात् यथा मेघदूतम् इति प्रसिद्धं दूतकाव्यं। कश्चित् कान्ता विरह गुरुणा स्वाधिकारात् प्रवृत्तः। एवं प्रकारेण मन्दाकान्ता छन्दसि निबद्धं काव्यमिदं। पूर्वमेघ उत्तरमेघ इति भागद्वये प्रकाशितमस्ति। शतककाव्यं, तत्र विविधानि शतकानि, भर्तृहरेः नीतिशतकं, शृङ्गारशतकं, वैराग्यशतकम् एवं प्रकारेण अन्यान्यपि अपि शतककाव्यानि भवन्ति। स्तोत्रकाव्यानि, विविधानि स्तोत्राणि वयं पठामः एव।
तो तादृशानि काव्यानि अन्योक्तिकाव्यम् अन्योक्तयः अन्योक्तीनां रे रे चातक सावधान मनसा मित्रक्षणं श्रूयताम् अम्बोदा बहवो वसन्ति गगने सर्वेपि नै तादृशाः। एवं प्रकारेण अन्यदेकम् उदाहरणं स्मरामि। नीरक्षीरविवेके हंसालस्यं त्वमेव तनुषे चेत् धरणीतलेऽस्मिन् कुलव्रतं पालयिष्यति कः। एवं प्रकारेण अन्योक्तीनां माध्यमेन जनानां कृते उपदेशः। नीतिकाव्यानि नीतिशतकम् इत्यादि मया उक्तमेव। गीतकाव्यं यानि काव्यानि गेयानि भवन्ति तानि गीतकाव्यानि। विमानकाव्यानि विमानानां विषये लिखितानि काव्यानि। यस्मिन् काले विमानानि न आसन् तस्मिन् काले कथं विमानकाव्यानाम् उद्भवः सम्भवेत्। तो इदानीं विमानानि सर्वत्र दृश्यन्ते, अतः इदानीं विमानकाव्यानां सर्जना जायते। केचन कवयः विमानेषु उपविश्य यानि काव्यानि लिखन्ति तान्यपि विमानकाव्यनाम्ना प्रकाश्यन्ते तैः। अपि च लहरी काव्यानि, तत्र पंडितराज जगन्नाथस्य गंगालहरी अमृतलहरी इत्यादि लहर्यः प्रसिद्धाः सन्ति। इदानीम् आधुनिक कविषु श्रीमतां डॉक्टर राधावल्लभ त्रिपाठी महोदयानाम् अपि तत्र रोटिका लहरी इति एकं प्रसिद्धं काव्यं पत्रकाव्यम् एतस्य अपि अहम् उल्लेखम् अग्रे करिष्यामि। गद्येषु अत्र प्राचीनप्रकाराः आख्यायिका कथा, आधुनिकप्रकारेषु लघुकथाः, दीर्घकथाः, उपन्यासाः। तत्र यथा अंबिकादत्तव्यासस्य शिवराज विजयम् इति प्रसिद्धम् ऐतिहासिकं वर्तते। अनन्तरम् अभिनन्दनम्, अभिनन्दनग्रन्थः, अभिनन्दनपत्रम्, अभिनन्दनपद्यानि इत्येवं प्रकारेण विभिन्नविधाः सन्ति। अनन्तरं कथानिकाः, लघ्व्यः कथाः, कथानिकाः इति उच्यन्ते। एवं प्रकारेण आधुनिकप्राचीनभेदैः सह काव्यस्य, खण्डकाव्यस्य, गद्यस्य च विविधाः प्रकाराः ये केऽपि भवितुमर्हन्ति तेषाम् अत्र समासेन वर्णनं मया कृतम्। इदानीं तृतीयः गद्यकाव्यस्य भेदः तत्र अर्थात् श्रव्यकाव्यस्य भेदः चम्पूः इति। चम्पूकाव्ये गद्यपद्ययोर्मिश्रणं भवति इति वयं सर्वे जानीमः एव। गद्यपद्यमयं काव्यं चम्पूरित्यभिधीयते प्रसिद्धेयं सूक्तिः। यथा तत्र त्रिविक्रम भट्टस्य नलचम्पू, नलचम्पू काव्ये श्लिष्ट रचना कृता अस्ति कविना। तत्र तेन रम्या रामायणी कथा इत्यस्मिन् सन्दर्भे एकं सुन्दरं पद्यं लिखितं। सदूषणापि निर्दोषा सखरापि सुकोमला कृता येन नमस्तस्मै रम्या रामायणी कथा। तो एवं प्रकारेण अत्र विरोधाभास अलंकारः। यः दोषयुक्तः सः निर्दोषः, या दोषयुक्ता सदूषणा दोषयुक्ता अस्ति सा कथं निर्दूषणा भवितुमर्हति। सखरा या कठोरा अस्ति सा पुनः सखरा च सुकोमला, खरेण सहितापि सुकोमला। अर्थात तत्र दूषण अर्थात खर दूषण इति नामकयोः राक्षसयोः अपि नामग्रहणं करणीयम् अर्थे। तो एवं प्रकारेण एतादृश्यः रचनाः तत्र कृताः सन्ति। महाकाव्यं, महाकाव्यानां विषये अत्र पूर्वोक्तानुसारेण सर्वेषामपि बिन्दूनां संक्षिप्तं विवरणं प्रस्तूयते। वयं जानीमो यत् यद्यपि संस्कृतकाव्यस्य उदयः प्रशान्तपावनेषु तपोवनेषु जातः, तथापि तदानीन्तन राजप्रासादेष्वपि संस्कृतकाव्यानां रचना जाता। यथा कालिदासो विक्रमादित्यस्य राज्ये राजकविः, तस्य रत्नेषु अन्यतमः आसीत्। बाणो हर्षवर्धनस्य राजसभायाम् आसीत् इति उल्लिखितमस्ति। तदानीं राजानः कवीनां समादरं कुर्वन्ति स्म। एवं प्रकारेण कवयः अपि राजसभासु उपविश्य काव्यानां रचनां चक्रुः। अत्र तावत् प्रमुख काव्य, महाकाव्य, खण्डकाव्यकाराणां परिचयः, तेषां काव्यानां च संक्षिप्तः परिचयः प्रदीयते। प्रसिद्ध महाकाव्यानि। अश्वघोषस्य बुद्धचरित महाकाव्यम्। एतस्मिन् महाकाव्ये 17 सर्गाः सन्ति। तत्र महात्मा बुद्धस्य सर्वाः अपि क्रियाः तेन कविना सम्यक्तया वर्णिताः सन्ति। कुमारदासस्य जानकी हरणं महाकाव्यम्। अत्र केचन
विद्वांसः वदन्ति 10 एव सर्गाः सन्ति, केचन वदन्ति 14 सर्गाः, अतः मया 10 तः 14 सर्गाः इति अत्र उल्लेखः कृतः अस्ति। पद्यमिदम् अग्रे एकम् उल्लिखितं, जानकी हरणं कर्तुं रघुवंशे स्थिते सति कविः कुमारदासश्च रावणश्च यदि क्षमः। रघुवंशस्य राज्ञाम् उपस्थित्यां यदि कोऽपि जानकी हरणं कर्तुं शक्नोति चेत् सः रावणः अस्ति अथवा कविः कुमारदासः, यः जानकी हरणं नामकं महाकाव्यं लिखितवान् इति। भारवेः किरातार्जुनीयं, तत्र 18 सर्गाः सन्ति। माघस्य शिशुपालवधं महाकाव्यं, तत्र 22 सर्गाः भवन्ति। महाकाव्यानां विषये बृहत्त्रयी लघुत्रयी इत्यपि द्वयोः पदयोः प्रयोगः भवति। तत्र कालिदासस्य भारवेः माघस्य च विषये प्रसिद्धेयम् उक्तिः, उपमा कालिदासस्य भारवेरर्थगौरवम् नैषधे पदलालित्यं माघे सन्ति त्रयो गुणाः। अर्थात कालिदासस्य उपमा सुप्रसिद्धा, भारवेः अर्थगौरवं प्रसिद्धं, नैषधे पदलालित्यं, माघे तु एते उपर्युक्ताः त्रयः अपि गुणाः सन्ति इति अस्य पद्यस्य भावः। श्रीहर्षस्य नैषधीयचरितं महाकाव्यं, तत्र 22 सर्गाः सन्ति। 30,800 श्लोकाश्च वर्तन्ते। एतद् अतिरिच्य अपि अन्येपि बहवो महाकवयः सन्ति, तेषां केवलः संक्षिप्तपरिचयः प्रदीयते मया अत्र विस्तरभयात्। अत्र भवन्तः पश्यन्ति कर्तुर्नाम, यथा अत्र रत्नाकरः, तस्य समयः 9वीं शताब्दी इति उल्लिखितः अस्ति पुस्तकेषु। कृतेर्नाम अस्ति हरविजयं महाकाव्यम्। अनन्तरं द्वितीयः अस्ति शिवस्वामी, 8वीं शताब्द्यां कप्फनाभ्युदयम् इति काव्यं लिखितवान्। क्षेमेन्द्रः 10वीं शताब्द्यां शशिवंश महाकाव्यम् अरचयत्। अभिनन्दः अपि 10वीं शताब्द्याम् एव कादम्बरी कथासारम् अलिखत्। भट्टार हरिश्चन्द्रः 5वीं शताब्द्यां धर्मशर्माभ्युदयम् इति काव्यं लिखितवान्। वासुदेवः 9वीं शताब्द्यां युधिष्ठिरविजयम् इति काव्यम् अलिखत्। महाकाव्यानाम् अनन्तरं केषाञ्चित् ऐतिहासिककाव्यानां वयमत्र वर्णनं करिष्यामः। यद्यपि यानि महाकाव्यानि मया अत्र वर्णितानि, तानि अतिरिच्यापि अन्यानि बहूनि महाकाव्यानि भवितुमर्हन्ति। केचन इदानीं नूतनाः अपि महाकवयः काव्यानि लिखन्ति, निरन्तरं प्रकाश्यन्ते च महाकाव्यानि। किन्तु अत्र अर्धघण्टावधौ एव मया निखिलस्यापि लौकिकसंस्कृतवाङ्मयस्य इतिहासस्य पाठनं करणीयम् इति कारणतः संक्षिप्य एव अहं वदिष्यामि। संस्कृतभाषानिबद्धेषु ऐतिहासिककाव्येषु प्रथमं तावत् नवसाहसाङ्कचरितम् आयाति। 5,000 ईस्वीये वर्षे पद्मगुप्तपरिमलेन रचितम् इदं काव्यं सुप्रसिद्धम् अस्ति। तदनन्तरं विल्हणस्य विक्रमाङ्गदेवचरितं, विक्रमाङ्गदेवचरिते 18 सर्गाः सन्ति। 11 शताब्द्याम् इदं महाकाव्यं रचितं। कल्हणस्य राजतरङ्गिणी, राजतरङ्गिण्याम् 8 तरङ्गाः सन्ति। 11 शताब्दी इति कालः। हेमचन्द्रस्य कुमारपालचरितं, तदनु सोमेश्वरस्य कीर्तिकौमुदी काव्यं, तत्र 63,201 इति अस्य काव्यस्य कालः। एवं प्रकारेण एतानि काव्यानि विहाय अपि अन्यानि तादृशानि काव्यानि सन्ति, येषु ऐतिहासिकघटनाः उल्लिखिताः सन्ति। शास्त्रकाव्येषु भट्टिस्वामिनो भट्टिकाव्यं सुप्रसिद्धमेव अस्ति। भवन्तः सर्वे जानन्ति तद्विषये लिखितं। दीपतुल्यः प्रबन्धोऽयं शब्दलक्षणचक्षुषां, शब्दलक्षणचक्षुषां कृते अयं प्रबन्धः, इदं महाकाव्यं दीपतुल्यः अर्थात् प्रकाशदायकः अस्ति इति। महाकाव्यानाम् अनन्तरम् ऐतिहासिककाव्यानि, ऐतिहासिककाव्यानाम् अनन्तरं क्रमः समायाति खण्डकाव्यानां, यानि खण्डकाव्यानि हि गीतिकाव्यानि इत्यपि उच्यन्ते जनैः। तत्र सर्वप्रथमं मेघदूतं महाकवेः कविकुलगुरोः कालिदासस्य प्रसिद्धेयं रचना।
अत्र पूर्वमेघः उत्तरमेघः इति भागद्वये मेघद्वारा सन्देशप्रेषणस्य मनोहारकं चित्रणं कृतमस्ति कविना। मन्दाक्रान्ता इति वृत्तं सर्वेषु अपि पद्येषु। कश्चित् कान्ता विरह गुरुणा स्वाधिकारात् प्रमत्तः शापे नास्तं गमित महिमा वर्षभोगेन भर्तुः इत्यादि। तदनु ऋतुसंहारम्। अत्रापि अनेकेषु पद्येषु सरलया शैल्या लघु लघु शब्दैः षण्णां ऋतूनां वर्णनं कृतमस्ति कविना। अनन्तरं गीतगोविन्दं जयदेवस्य विश्वप्रसिद्धमेव अस्ति। अमरुशतकम्, अमरुकवेः अमरुशतकं यथा नीतिशतकम् अस्ति तथैव इदं काव्यं। पण्डितराजजगन्नाथस्य लहर्यः। पण्डितराजजगन्नाथः गङ्गालहरीं, सुधालहरीं, अमृतलहरीं, करुणालहरीं अन्यानि च शतककाव्यानि लिखितवान् अस्ति। तस्य गङ्गालहर्यां यथा अन्यत्र च गङ्गायाः विषये इदानीं नमामि गङ्गे इति परियोजना भारत सर्वकारद्वारा सञ्चाल्यते निखिलेपि भारते। तु तदा पण्डितराजः जगन्नाथः गङ्गायाः विषये लिखितवान् अस्ति। हिमाद्रे सम्भूता विहरसि तदङ्के हिममये, ततो भूमिं याता विचरसि सुहासा समतले, पुनासि त्वं लोकान् प्रवहसि समुद्रं प्रति सदा, अहो दिव्ये गंगे भवतु सुखदं नस्तव जलम् इत्यादि। अन्यानि चापि भर्तृहरिशतकानि। भल्लटशतकं, हरिहरसुभाषितं, भल्लरशतकञ्च अत्र गीतकाव्येषु खण्डकाव्येषु प्रसिद्धमेव अस्ति। भर्तृहरेः नीतिशतकस्य पद्यमेकं यत्र संस्कृतभाषायाः वैशिष्ट्यं प्रतिपादितमस्ति। भर्तृहरिः कथयति अन्यानि सर्वाणि अपि आभूषणानि कालवशात् काले जाते सति क्षीयन्ते, नष्टानि भवन्ति, किन्तु वाग्भूषणं सर्वदा एव जनस्य अलङ्कारं करोति इति। तत्पद्यं केयूराणि न भूषयन्ति पुरुषं हारा न चन्द्रोज्ज्वला, केयूराणि न भूषयन्ति पुरुषं हारा न चन्द्रोज्ज्वला, न स्नानं न विलेपनं न कुसुमं नालङ्कृता मूर्धजाः, वाण्ये का समलङ्करोति पुरुषं या संस्कृता धार्यते, क्षीयन्ते खलु भूषणानि सततं वाग्भूषणं भूषणम्। एवं प्रकारेण शार्दूल विक्रीडितं वृत्तम् अत्र। अर्थात वाचः आभूषणं यद् भवति तदेव सार्वकालिकम् आभूषणं कस्यापि जनस्य इति। एवं प्रकारेण एतानि शतककाव्यानि, खण्डकाव्यानि, गीतकाव्यानि वा संस्कृतसाहित्यस्य रत्नभूतानि सन्ति। इदानीं क्रमः आयाति स्तोत्रसाहित्यस्य। यदा वयं संस्कृतभाषायाः चर्चां कुर्मः तदा विभिन्न देवीनां देवानां च स्तुतौ निर्मितसाहित्यं मनसि आयाति। येषु काव्येषु ग्रन्थेषु वा काञ्चित् देवताम् उद्दिश्य कविना नतिर्निबध्यते तत् स्तोत्रम्। स्तोत्रस्य परिभाषेयं भवितुमर्हति। यथा वेदे अपि यजुर्वेदे तत्र रुद्रस्य वर्णनं कृतं रुद्रसूक्ते। तो तत्र हरिः ओं नमस्ते रुद्रमन्यव उतोतैखवे नमः, बाहुभ्यामुतते नमः, जाते रुद्रशिवा तनुर्घोरा पापकाशिनी इत्यादि सर्वेषु मंत्रेषु प्रायः नमः इत्यस्य प्रयोगः। नमनं करोति। वेदतः परतः पुराणेषु चापि स्तोत्राणि प्राप्यन्ते। अन्यानि प्रसिद्धानि स्तोत्राणि
यानि अत्र संस्कृतसाहित्ये लौकिकसंस्कृतसाहित्ये प्राप्यन्ते तेषु मयूरस्य सूर्यशतकं प्रसिद्धमस्ति। शङ्कराचार्यपादानाम् अपि विविधानि स्तोत्राणि आदिजगद्गुरवः शङ्कराचार्यपादाः तेषां तत्र दुर्गासप्तशत्याः पुस्तकस्य अन्ते देवी अपराधक्षमापणस्तोत्रम् इति नाम्ना यद् स्तोत्रं तद् अस्माभिः सर्वैः अपि नवरात्रदिवसेषु परमया श्रद्धया पठ्यते। न मन्त्रं नो यन्त्रं तदपि च न जाने स्तुतिमहो न चाह्वानं ध्यानं तदपि च न जाने विलपनं परं जाने मातस्त्वदनुसरणं क्लेशहरणं कुपुत्रो जायेत क्वचिदपि कुमाता न भवति। केषाञ्चित् पद्यानां काश्चन पंक्तयः अत्र मया उक्ताः। मया पञ्चाशीतेरधिकमपनीते तु वयसि चिताभस्मा लेपो गरलमसनं दिक्पटधरो। एवं प्रकारेण शिवमहिम्नस्तोत्रम् अन्यानि स्तोत्राणि भैरवस्तोत्रं गंगास्तोत्रं विष्णुसहस्रनामस्तोत्रं यस्य स्मरणमात्रेण जन्म संसार बंधनात् विमुच्यते नमस्तस्मै विष्णवे प्रभव विष्णवे। एवं प्रकारेण अन्यानि यानि स्तोत्राणि तत्र जगद्धरस्य स्तुति कुसुमांजलिः प्रसिद्धा एव अस्ति। उत्पलदेवस्य शिवस्तोत्रावली। अत्र इदानीम् एका नूतना श्रीशतस्तोत्री तत्र गतमासस्य 30 दिनाङ्कात् आरभ्य जुलै मासस्य 4 दिनाङ्कं यावत् अस्माकं संस्थायां भारतीय दार्शनिक अनुसंधान परिषदः माध्यमेन एका कार्यशाला समायोजिता। तस्यां कार्यशालायाम् उद्घाटनसत्रे जगद्गुरवः आचार्य रामभद्राचार्य महोदयाः समुपस्थिताः आसन्। तैः तत्र श्रीशतस्तोत्री सर्वेभ्यः प्रदत्ता। सा मया पठिता। तो जगद्गुरूणां श्रीशतस्तोत्री तत्र शतसंख्याकाः देवाः उक्ताः सन्ति। तैः विभिन्न छन्दसु विभिन्नानि पद्यानि विरचितानि सन्ति। तो एवं प्रकारेण इदानीम् अपि स्तोत्रसाहित्यं लिख्यते इति वयं वक्तुं शक्नुमः। अपि च जैनबौद्धस्तोत्राण्यपि इदानीं संस्कृतसाहित्ये सन्त्येव। स्तोत्रसाहित्यस्य अनन्तरं क्रमः आयाति दृश्यकाव्यानां। दृश्यकाव्यानि अर्थात् रूपकाणि। रूपकाणि 10 भवन्ति इति मया पूर्वमेव उक्तम्। एतद् अतिरिच्य दृश्यकाव्यानां विषये इतोपि ज्ञातुं तत्र भवतां पाठ्यक्रमे उत्तररामचरितम् इति नाटकं निर्धारितमस्ति। तस्य अपि 3 अङ्काः मया पाठिताः सन्ति। तस्य प्रथमभागे एतस्य विषये विस्तरेण चर्चा कृता अस्ति। अश्वघोषस्य शारिपुत्रप्रकरणं 6 अङ्कैः रूपेतम् इदम् आद्यं नाटकं तस्य। अन्येपि नाटके स्तः। कालिदासस्य अभिज्ञानशाकुन्तलं नाटकं विश्वप्रसिद्धं। मालविकाग्निमित्रं नाटकं विक्रमोर्वशीयञ्च इति नाटकत्रयम्। अभिज्ञानशाकुन्तलविषये काव्येषु नाटकं रम्यं तत्र रम्या शकुन्तला तत्रापि च चतुर्थोऽङ्कः तत्र श्लोकचतुष्टयं पातुं न प्रथमं व्यवस्यति जलं युष्माश्वपि तेषु या। एवं प्रकारेण शकुन्तलायाः वर्णनं तत्र महाकविना कालिदासेन कृतम्। अपि च मालविकाग्निमित्रं नाम नाटकस्य प्रथमाङ्कस्य 16तमं पद्यम् अत्र मया वक्तुम् इष्यते। तत्र सः वदति शिक्षकाणां विषये। केचन शिक्षकाः तत्र विषयस्य व्याख्याने पटवः भवन्ति। केचन च विषयस्य ज्ञानं सम्यक्तया धारयन्ति किन्तु ते व्याख्यानं कर्तुं न शक्नुवन्ति। अतः शिक्षकस्य कृते उभयमपि आवश्यकम् इति कालिदासः वदति। श्लिष्टा क्रिया कस्यचिदात्मसंस्था संक्रान्तिरन्यस्य विशेषयुक्ता यस्योभयं साधु शिक्षकाणां धुरि प्रतिष्ठापयितव्य एव। अनन्तरम् अग्रे कथयति यस्यागमः केवलजीविकायै तं जानपण्यं वणिजं वदन्ति। मालविकाग्निमित्रं नाम नाटकस्य एते 2 अपि पद्ये। अर्थात संभाषणम् अपि च संप्रेषणकौशलं कस्यापि शिक्षकस्य कृते विशिष्टं शस्त्रं भवति। एतद् विना
कोऽपि शिक्षकः उत्तमतया पाठयितुम् एव न शक्नोति। अतः शिक्षकाणां कृते इदम् आवश्यकं, छात्राणां कृते अपि इदम् आवश्यकं यत् ते विषयज्ञानेन सह तस्य ज्ञानस्य सम्प्रेषणकौशलम् अपि धारयेयुः सम्यक्तया। विशाखदत्तस्य मुद्रा राक्षसं नाम नाटकं प्रसिद्धमेव। तत्र स्त्रीपात्रस्य अभावः इत्येव अस्य नाटकस्य वैशिष्ट्यं। भवभूतेः उत्तररामचरितं महावीरचरितं चेति नाटके सुप्रसिद्धे स्तः। उत्तररामचरितविषये मया उक्तमेव, तत्त्वपि पाठितमस्ति। हर्षनृपतेः रत्नावली नाटिका, प्रियदर्शिका, नागानन्दञ्च। अत्र एतदपि मया वक्तव्यमस्ति यद् राष्ट्रीयसंस्कृतसंस्थानेन प्रतिवर्षं वसन्तोत्सव नाम्ना किमपि विशिष्टम् आयोजनं क्रियते। तत्र विभिन्ननाटकानां मञ्चनं भवति। तदनन्तरं तस्य सान्द्रमुद्रिकाः निर्मीयन्ते। यानि नाटकानि, यानि रूपकाणि प्रथमं, द्वितीयं, तृतीयम् इति स्थानं प्राप्नुवन्ति, तेषां नाटकानाम् अभिनयस्य सङ्ग्रहः तैः सान्द्रमुद्रिकायाः गुच्छरूपेण प्रकाश्यते। षडधिकद्विसहस्रतमे वर्षे अस्माभिरपि मध्यमव्यायोगः इति नाटकम् अभिनीतमासीत्। तस्यापि तत्र भवन्तः प्राप्तुं शक्नुवन्ति सान्द्रमुद्रिकां। भट्टनारायणस्य वेणीसंहारं प्रसिद्धमेव अस्ति। शूद्रकस्य मृच्छकटिकं नाम नाटकं संस्थानेन इदमपि अभिनीतमस्ति। भासस्य 13 रूपकाणि सन्ति। तेषु कर्णभारः, मध्यमव्यायोगः इत्यादीनि, प्रतिमानाटकम् इत्यादीनि सुप्रसिद्धानि नाटकानि सन्ति। मध्यमाव्यायोगस्य, कर्णभारस्य, वेणीसंहारस्य, मृच्छकटिकस्य एतेषां सर्वेषामपि नाटकानां भवन्तः सान्द्रमुद्रिकां राष्ट्रीयसंस्कृतसंस्थानात् प्राप्तुं शक्नुवन्ति। उपर्युक्तानि प्रसिद्धानि रूपकाणि सन्ति। एतानि रूपकाणि अतिरिच्य अन्यानि अपि रूपकाणि वर्तन्ते। इदानीं समयाभावात् अहं तेषां चर्चां न करिष्यामि। आधुनिकनाटककाराः, आधुनिकनाटककारेषु तत्र श्रद्धेय अभिराज राजेंद्र मिश्र महाभागाः, येषां नाटकानि अपि सम्पूर्णानन्दसंस्कृतविश्वविद्यालयस्य प्राङ्गणे अन्यत्र चापि अभिनीतानि सन्ति। प्रोफेसर राधावल्लभ त्रिपाठी महाभागानां तत्र उत्तराखण्डस्य पाठ्यक्रमे अपि नाटकं चलति। अपि च डॉक्टर कीर्तिवल्लभः शक्टा एतादृशाः अन्येपि नाटककाराः उत्तराखण्डे समग्रेपि भारते सन्ति, ये साम्प्रतम् अपि नाटकानि रचयन्ति, प्रकाशयन्ति च। चम्पूकाव्यानि, नाटकानाम् अनन्तरं चम्पूकाव्यानां क्रमः। गद्यपद्यमयं काव्यं चम्पूरित्यभिधीयते। यस्मिन् काव्ये गद्यं पद्यं च मिश्ररूपेण भवति तदेव काव्यं चम्पू। गद्यपद्यमयी वाणी चम्पूरित्यभिधीयते इत्यपि केचन वदन्ति। अत्र चम्पूकाव्यस्य लक्षणं कृतं। क्वचिदत्र भवेतार्या क्वचिद् वक्त्रापवक्त्रके आदौ पद्यैर्नमस्कारः खलादेर्वृत्तकीर्तनं। कथयति क्वचित् आर्यावृत्तस्य प्रयोगः भवेत्, क्वचिच्च वक्त्रापवक्त्रके। किन्तु चम्पूकाव्यस्य आदौ पूर्वं पद्यैः नमस्कारः करणीयः, अर्थात् मङ्गलाचरणं करणीयं। मङ्गलाचरणं त्रिविधं, नमस्कारात्मकम्, आशीर्वादात्मकं, वस्तुनिर्देशात्मकं चेति। अनन्तरं खलस्य साधोर्वा वृत्तस्य कीर्तनं करणीयम्। उत्तमानाम् अनुत्तमानां तत्सर्वमपि चम्पूकाव्ये भवति। नलचम्पूः, मदालसाचम्पूः इत्यादयः त्रिविक्रमभट्टस्य चम्पूकाव्यानि सुप्रसिद्धानि एव सन्ति। भवन्तः तानि अपि पठितुं शक्नुवन्ति। तत्र चम्पूकाव्यस्य उदाहरणं मया पूर्वमपि उक्तमासीत्। सदूषणापि निर्दोषा, सखरापि सुकोमला, नमस्तस्मै कृतायेन रम्या रामायणी कथा, न वापि न पयोधरा, एवं प्रकारेण अन्यानि अपि पद्यानि तत्र सन्ति। त्रिविक्रमभट्ट कविमतिरिच्य सोमप्रभसूरिः, हरिचन्द्रः, भोजराजस्य प्रसिद्धाः चम्पूकाराः सन्ति संस्कृतसाहित्ये। गद्यकाव्यानि, चम्पूकाव्यस्य अनन्तरं गद्यकाव्यस्य क्रमः। गद्यं कवीनां निकषं वदन्ति इत्युक्तिः सुप्रसिद्धा एव। सुबन्धोर्वासवदत्ता बाणभट्टस्य कादम्बरी कथा, दण्डिनः अवन्ति सुन्दरी कथा इति प्रसिद्धरचनाः सन्ति। सर्वत्र पाठ्यक्रमे पाठ्यन्ते निखिलेपि भारते। यथोक्तं जाते जगति वाल्मीकौ कविरित्यभिधाभवत्, कवि इति ततो व्यासे कवयस्त्वयि दण्डिनी। अर्थात यदा जगति वाल्मीकेः आविर्भावः जातः तदा कविः, आदिकविः इति एवं प्रकारेण अभिधानं जातम्।
अनन्तरं व्यासस्य महाभारतम् आगतं तदा कवि अर्थात द्विवचनस्य प्रयोगः। एकः कविः वाल्मीकिः, द्वितीयः कविः वेदव्यासः। कविः कवि। अनन्तरं कवयः। कवयः इति शब्दप्रयोगः कदा? दण्डिनी सप्तम्याम् एकवचने यदा दण्डिनः आविर्भावः जातः तदा। तो एवं प्रकारेण दण्डिनः अत्र वैशिष्ट्यं प्रतिपादनं। त्रयो दण्डिप्रबन्धाश्च त्रिषु लोकेषु विस्तृताः इत्यपि सूक्तिः सुप्रसिद्धा एव। अर्वाचीनाः ये गद्यकाव्यकाराः सन्ति तेषां नामानि अत्र उच्यन्ते। यथा पंडित अंबिकादत्त व्यासः तस्य शिवराज विजयम् इति रचना सुप्रसिद्धा अस्ति। अन्ये च यथा तत्र अल्मोड़ा जनपदस्य पाण्डे महाभागस्य एका प्रसिद्धा रचना या बाणभट्टस्य कादम्बरी तुल्या एव अस्ति। तो एवं प्रकारेण गद्यकाव्यस्य इतिहासः। गद्यकाव्यस्य अनन्तरं गद्यकाव्ये एव कथा कथानिकाः। अहं यथा पूर्वम् उक्तवान् आसं कथासाहित्यं। भारते कथायाः द्वौ प्राचीनभेदौ स्तः। एका भवति उपदेशात्मिका कथा यत्र उपदेशमाध्यमेन जनानां बोधनं क्रियते। द्वितीयः भेदः अस्ति मनोरञ्जककथाः इति। जनानां मनोरञ्जनाय याः कथाः लिख्यन्ते ताः। मनोरञ्जककथानां प्राचीनः सङ्ग्रहो बृहत्कथा नाम्ना वर्तते। कथा सरित्सागरः, क्षेमेन्द्रस्य बृहत्कथा मञ्जरी, वेतालपञ्चाशिका, शिवदासेन लिखितोऽयं ग्रन्थः इति केचिद् वदन्ति एव। पंचतंत्रकथाः। पंचतंत्रकथाः सुप्रसिद्धाः सन्ति। तत्र मित्रभेद, मित्रप्राप्तिः एवं प्रकारेण विभिन्न प्रसंगाः सन्ति। पशूनाम् अपि तत्र वर्णनं भवति। तेषां माध्यमेन जनानां कृते नूतन नूतन सन्देशाः प्रदीयन्ते। हितोपदेशः नारायण नामकेन पंडितेन एतासां कथानां संग्रहः कृतः अस्ति इति उच्यते, तत्र उल्लिखितम् अस्ति। एतदतिरिच्यं साहित्यशास्त्रम् अलङ्कारशास्त्रं वा तत्र भरतस्य नाट्यशास्त्रं सुप्रसिद्धमस्ति। अनन्तरं भामहस्य काव्यालङ्कारः, दण्डिनः काव्यादर्शः, वामनस्य काव्यालङ्कारसूत्रं, कुन्तकस्य वक्रोक्तिजीवितं, भोजराजस्य सरस्वतीकण्ठाभरणं, मम्मटस्य काव्यप्रकाशः। तत्र मम्मटेन काव्यप्रकाशे काव्यस्य लक्षणानि कृतानि सन्ति। उत्तमकाव्यं, मध्यमकाव्यं, अधमकाव्यं एवं प्रकारेण बहवः तत्र काव्यप्रकाराः, काव्यदोषाः, काव्यस्य ये केपि तत्र घटकाः भवितुमर्हन्ति तेषां सर्वेषां निरूपणं। विश्वनाथेन साहित्यदर्पणे अपि काव्यस्य विभिन्नघटकानां, विभिन्नतत्त्वानां निरूपणं कृतमस्ति। तददोषौ शब्दार्थौ सगुणावनलङ्कृति पुनः क्वापि एवं प्रकारेण शक्तिर्निपुणता काव्यज्ञ शिक्षाभ्यास इति हेतुस्तदुद्भवे। शक्तिर्निपुणता लोकशास्त्र काव्याद्यवेक्षणात् काव्यज्ञ शिक्षाभ्यासः इति हेतुस्तदुद्भवे इति एवं प्रकारेण काव्य हेतुं निर्दिशति मम्मटाचार्यः। इत्थमत्र रस अलंकार रीति वक्रोक्ति ध्वनि औचित्य संप्रदायाः प्रसिद्धाः सन्ति। ध्वनि संप्रदायस्य ध्वन्यालोक इति ग्रंथकारः आचार्य आनंदवर्धनाचार्यः, तस्य ग्रंथः अपि प्रसिद्धः एव अस्ति। एवं प्रकार विभिन्न ग्रंथानां वर्णनानन्तरम् अस्माकं संस्कृत साहित्यस्य एव अंगभूतानि सुप्रसिद्धानि दर्शनानि आस्तिक नास्तिक भेदेन वैदिका वैदिक भेदेन वा द्विधा वर्तन्ते। तत्र वैदिक आस्तिक दर्शनानि षट् संख्याकानि सन्ति। तानि च न्यायदर्शनं, वैशेषिकदर्शनं, सांख्यदर्शनं, योगदर्शनं, मीमांसादर्शनं, वेदान्तदर्शनं च। अत्र एतेषु दर्शनेषु सांख्य न्याययोः सर्वत्र पाठः भवति। वेदान्तस्य अपि वेदान्तसार इति पुस्तकमाध्यमेन सर्वे जानन्ति एव। योगस्य इदानीं निखिलेपि धरणीतले प्रचारः जातः अस्ति। योगस्य यः प्रायोगिकपक्षः अस्ति योगश्चित्तवृत्तिनिरोधः, तत्र अष्टाङ्गयोगः, आसनं, प्राणायामः, ध्यानः, समाधि इत्यादि अष्टौ अङ्गानि यानि सन्ति तेषाम्
इदानीं सर्वेषु देशेषु प्रयोगः। तत्र जून मासे योगदिवसोऽपि अस्मिन् वर्षे द्वितीयः योगदिवसः महता उल्लासेन समायोजितः। एवं प्रकारेण एतानि दर्शनानि अस्माकं मार्गदर्शनं कुर्वन्ति। एतद् अतिरिच्य नास्तिकदर्शनान्यपि वर्तन्ते। तेषु चार्वाकदर्शनं, बौद्धदर्शनं, जैनदर्शनम् इति। चार्वाकदर्शनवादिनां मतमस्ति यावत् जीवेत् सुखं जीवेत्, ऋणं कृत्वा घृतं पिबेत्, भस्मीभूतस्य देहस्य पुनरागमनं कुतः। एतेषाम् अहम् अत्र व्याख्यानं न करिष्यामि, यतोहि कालाभावः। अनन्तरम् अर्वाचीनसंस्कृतसाहित्यम्। अर्वाचीनसंस्कृतसाहित्ये यद्यपि अनेके शताधिकाः सहस्राधिकाः साहित्यकाराः सन्ति, अहं कविसम्मेलनेषु यत्र तत्र गच्छामि तत्र साहित्यकारैः सह मम मेलनमपि भवति, किन्तु अत्र मया आंशिकरूपेण केषाञ्चित् साहित्यकाराणाम् एव नामानि दत्तानि सन्ति। प्रमुखाः ये साहित्यकाराः सन्ति तेषु प्रोफेसर् अभिराज राजेन्द्र मिश्र महाभागाः। एतेषां गीतानि, गलज्जलिकाः, काव्यानि, नाटकानि च सुप्रसिद्धानि सन्ति। प्रोफेसर् सत्यव्रत शास्त्री महाभागाः द्वितीय संस्कृत आयोगस्य अध्यक्षाः अपि सन्ति इमे। एतेपि विभिन्न विधासु साहित्यं लिखितवन्तः। तथैव डॉक्टर रमाकांत शुक्ल महाभागानां भाति में भारतम् इति गीतं सुप्रसिद्धम् अस्ति। डॉक्टर श्रीकृष्ण सेमवालः, प्रोफेसर हरिनारायण दीक्षितः, एतेषां भीष्मचरितं, गोल्लदेवचरितम् इति महाकाव्यद्वयम् अतीव प्रसिद्धम्। डॉक्टर इच्छाराम द्विवेदी महोदयाः तत्र लाल बहादुर शास्त्री विश्वविद्यालये पाठयन्ति। एतेषामपि कविताः मनोहारिण्यः कविताः सन्ति। एतेषामपि अनेकानि पुस्तकानि प्रकाशितानि। एतान् अतिरिच्य ये अत्र मया काव्यकाराः, आधुनिक काव्यकाराः वर्णिताः, एतान् अतिरिच्य अन्येपि बहवः काव्यकाराः अत्र उत्तराखण्डेपि अनेके सन्ति। अर्वाचीन संस्कृत साहित्ये नावीन्यं ये आधुनिक कवयः सन्ति ते इदानीं प्राचीनां पारंपरिकीं पद्धतिम् अनुसृत्य गीतानि, काव्यानि तु लिखन्ति एव, किन्तु नूतनाः अपि तत्र विधाः आविष्कृताः सन्ति। यथा हिन्द्यां, उर्दू भाषायां च गलज्जलिकाः भवन्ति, तद्वदेव संस्कृते अपि लिख्यन्ते। कथाः, कथानिकाः, उपन्यासाश्च लिख्यन्ते। विज्ञानप्रहेलिकाः लिख्यन्ते। यथा पूर्वं केवलं प्रहेलिकाः भवन्ति स्म, इदानीं वैज्ञानिकविषयान् आदाय विज्ञानप्रहेलिकाः अपि लिख्यन्ते। पत्रम्, अभिनन्दनपत्रं, पत्रकाव्यं, विमानकाव्यं, नूतन अद्भुतविषयेषु च रचनाः इदानीं यथा ATM यन्त्र, यन्त्राष्टकम् इत्यादि एतादृशविषयेषु रचनाः जायन्ते। छात्राः संस्कृतभाषायाः साहित्यस्य इतिहासे अस्मिन् एकके 4 भागेषु भवद्भिः यत् पठितं तदित्थम् अस्ति। सारांशतः प्रथम भागे भवद्भिः यत् पठितं भाषायाः अर्थः, भाषायाः विविधरूपाणि, संस्कृतम् इति शब्दप्रयोगः, संस्कृतं प्राकृतञ्च, संस्कृतभाषायाः उद्भवः, संस्कृतभाषायाः शब्दनिर्माणप्रक्रिया, संस्कृतभाषायाः व्याकरणं तद्वैशिष्ट्यं, संस्कृतस्य लोकभाषात्वं, व्यवहारभाषा च। द्वितीये भागे भवन्तः पठितवन्तः वेदाः, वेदपरिचयः, रचनाकालः, ब्राह्मणग्रन्थपरिचयः, आरण्यकपरिचयः, उपनिषत्परिचयः, वेदाङ्गानि च इति। अस्य एव एककस्य तृतीये भागे तत्र भवद्भिः पठितम् आदिकाव्यं रामायणं, रामायणस्य रचनाकालः, महाभारतं तस्य रचनाकालः, पुराणानि, पुराणानां श्लोकसंख्या तद्रचनाकालः, उपपुराणानि च। चतुर्थे अन्तिमे च भागे इदानीं भवन्तः पठितवन्तः महाकाव्यानि, ऐतिहासिककाव्यानि, खण्डकाव्यानि, गीतिकाव्यानि वा, स्तोत्रसाहित्यं, दृश्यकाव्यप्रकरणं, नाटककाराश्च, चम्पूकाव्यानि, गद्यकाव्यानि, कथासाहित्यं, साहित्यशास्त्रम्, अलङ्कारशास्त्रं च, दर्शनानि, अर्वाचीन संस्कृतसाहित्यम्, अर्वाचीन संस्कृतसाहित्यकाराश्च। एवम् आहत्य मया सर्वे पक्षाः अत्र समासेन स्पृष्टाः सन्ति। विस्तृतज्ञानाय भवद्भिः पुस्तकानाम् अध्ययनं विधेयम्। अहम् अस्मिन् भागे अधिकं न वदामि इत्यलं। भवेत् तावत् शुभं, मङ्गलं। नमो।